वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्, संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं, संस्कृतस्य सदा भक्तो, वन्दे संस्कृतमातरम्, संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये, वन्दे संस्कृतमातरम्, हिन्दुधर्मं समाजं च पवित्रां संस्कृतं तथा, संरक्षणनु कुर्याम विश्वं शान्ति समन्वितम्। वर्गविवरणानि प्रतिदिनं नववादनतः सार्धनववादनपर्यन्तं ईस्टर्न् टैम् समये फ्री कान्फरेन्स् काल् माध्यमेन अस्मिन् वर्गः भवति। सप्तश्लोकान्येव अद्य शृणुमः। ध्वनिमुद्रणं त्रिवारं शृणुमः, म्यूट् मध्ये स्थित्वा अनुवदामः च। प्रतिश्लोके पदानि कानि सन्ति इति वयं पश्यामः। अद्य विशेष क्रीडः नास्ति। अग्रे गच्छामः। मङ्गलाचरणम्। यस्य ज्ञानदया सिन्धोरगाधस्य नगा गुणाः, सेव्यतामक्षयो धीराः सश्रियै चामृताय। इदानीं श्लोकान् प्रति गच्छामः। कृतं तृतीया कृतं त्रिहल्यं कृतीत्यमपि तस्मिन्। पश्यामः परन्त नपुंसकलिङ्ग बीजाकृत शब्दस्य पदमस्ति बीजाकृतम्। परन्त त्रिषु लिङ्गेषु भवितुम् अर्हति, बट् परन्तु इदानीं नपुंसकलिङ्गे मध्ये अस्ति। उत्कृष्ट मूलशब्दस्य पदमस्ति उत्कृष्टम्। तदौ पदे द्वयोः अपि अर्थः समानमेव। बीजवापोत्तरं कृष्टक्षेत्रम्। इदानीं पश्यामः। उक्तकृष्टम् इत्युक्ते उक्तं पश्चात् कृष्टम्। आदौ उक्तम् इत्युक्ते बीजः इत्युक्ते सीड्स्। बीजः यदि वयं व्यापं कुर्मः तदनन्तरं कृष्टं कुर्मः। अकारान्त त्रिषु लिङ्गेषु भवितुम् अर्हति, किन्तु इदानीं पदम् अस्ति नपुंसकलिङ्गमध्ये। सीत्य मूलशब्दस्य पदमस्ति सीत्यम्। अकारान्त त्रिषु लिङ्गेषु भवितुम् अर्हति, कृष्ट मूलशब्दस्य पदमस्ति कृष्टम्। अकारान्त नपुंसकलिङ्ग हल्यवत् मूलशब्दस्य पदमस्ति हल्यवत् एवं हल्यवद्। यदि समासः अस्ति तर्हि हल्यवद् भवितुमर्हति इति अहं मन्ये। कृष्टक्षेत्रं, कृष्टक्षेत्रम् इत्युक्ते फ्लोयिङ्ग् सील् आङ्ग्लभाषां वदामि चेत्। सीत्यं सीतया समिथम् इति सीत्यं। सीता इत्युक्ते हलम्। वयं सर्वे जानीमः सीतामाता कृष्णक्षेत्रमध्ये आविर्भवति। तदनन्तरं तस्याः नाम सीता अस्ति आसीत्। अकारान्त त्रिषु लिङ्गेषु भवितुमर्हति, त्रिगुणाकृत मूलशब्दस्य पदमस्ति त्रिगुणाकृतम्। एवम् अकारान्त त्रिषु लिङ्गेषु भवितुमर्हति, तृतीयाकृत मूलशब्दस्य पदमस्ति तृतीयाकृतम्। सर्वे समान अर्थ एव। ऐ एम् जस्ट् लिसनिङ्ग्। Uh,
भवान् कृपया म्यूट् मध्ये and I tried to search on the web for the wording and it's not clear as the message says. So I just dropped it. In any case, this apartment is not under rent control. I don't know, but you didn't clearly state it. They're saying this. म्यूट् मध्ये स्थित्वा शृणुमः वि केन् जस्ट् से दिस् रेन् देर् इस् नो रेन् कण्ट्रोल् बट् देट् वुड् बि कैण्ड् आफ् इन् ले लेङ्ग्वेज् एण्ड् महोदय नटराज महोदय म्यूट् करोतु कृपया नटराजः म्यूट् ऐ डोण्ट् नो वेर् टु एड् इट् ऐ नो विच् पेराग्राफ् बट् अहमेव नटराजः मे बि अण्डर् द रेण्ट् महोदय धीम महाजन् महोदय म्यूट् कृतु अहं कृतवान् इदानीं अल् इदानीं वारत्रयकृष्णक्षेत्रम् इति अर्थः इत्युक्ते त्रिगुण त्रिवारं यदि वयं कृष्णं कर्तुं शक्यते इति क्षेत्रं त्रिगुणाकृतम् एवं तृतीयाकृतम् इति मन्ये वयं सर्वे जानीमः राबि कारिस् जायस् इति त्रिवारं कृष्णं कर्तुं शक्यते किन्तु किञ्चित् क्षेत्रे द्विवारमेव कृष्णं कर्तुं शक्यते वारत्रयकृष्णक्षेत्रम् इति अर्थः पश्चात् द्वयोः पदौ अर्थः एव अकारान्त त्रिषु लिङ्गेषु भवितुमर्हति त्रिहल्य मूलशब्दस्य पदमस्ति त्रिहल्यम् अकारान्त त्रिषु लिङ्गेषु भवितुमर्हति त्रिशीत्य मूलशब्दस्य पदमस्ति त्रिशीत्यम् इदानीं पुनः शृणुमः त्रिगुणाकृतं तृतीयाकृतं त्रिहल्यं तृतीयमपि तस्मिन् पुनरेकवारं शृणुमः बीजाकृतं तोत्तकृष्टे तीत्यं कृष्टं च हल्यवत् त्रिगुणाकृतं तृतीयाकृतं त्रिहल्यं तृतीयमपि तस्मिन् द्विगुणाकृते तु तत्सर्वं द्विपूर्वं शम्भाकृतमपीह द्रोणाढकादिवापादयो द्रौणिकाढकिकादयः वयं पश्यामः वयं पूर्वश्लोके दृष्टवन्तः त्रिवारं यदि कृष्णं भवितुमर्हति तत् कृष्णक्षेत्रं त्रिवारकृष्णक्षेत्रम् इति वयं दृष्टवन्तः अकारान्त त्रिषु लिङ्गेषु भवितुमर्हति मूलशब्दस्य पदं द्विगुणाकृतः मूलशब्दस्य पदमस्ति द्विगुणाकृतम् एवम् अकारान्त त्रिषु लिङ्गेषु भवितुमर्हति द्वितीयाकृत मूलशब्दस्य पदमस्ति द्वितीयाकृतम् अर्थः समानमेव अकारान्त त्रिषु लिङ्गेषु भवितुमर्हति द्विहल्य मूलशब्दस्य पदमस्ति द्विहल्यम् अकारान्त त्रिषु लिङ्गेषु भवितुमर्हति द्विशीत्य मूलशब्दस्य पदमस्ति द्विशीत्यम्
अकारान्त त्रिशलिङ्गेषु भवितुमर्हति. शम्बाकृत शम्बाकृतं मूलशब्दस्य पदमस्ति. अर्थः एतानि पदानि सर्वे पर्यायपदानि एव. द्विवारकृष्टक्षेत्रम् अकारान्त त्रिशलिङ्गेषु भवितुम् अर्हति. द्रौणिक मूलशब्दस्य पदमस्ति. द्रौणिकः अर्थः द्रोणपरिमित व्रीहिवापयोग्यक्षेत्रम्. इदानीं पश्यामः द्रोण इत्युक्ते एकतरस्य मेजर् आङ्ग्लभाषां वदामि चेत् यदि वयं कृष्णक्षेत्रे एकद्रोण तरस्य धान्यं कृष्णं कर्तुं शक्नोमि शक्नुमः तत् क्षेत्रं द्रोणपरिमित व्रीहवापयोग्यक्षेत्रम् इति मन्ये. अकारान्तत्रिशलिङ्गेषु भवितुमर्हति. आडकिक मूलशब्दस्य पदमस्ति. आडकिकः आडकपरिमित व्रीहवापयोग्यक्षेत्रम्. आडक एक आडकः अस्ति चेत् त्रीणि किलो पर्याय परिमित धान्यम्. अकारान्ततृष्लिङ्गेषु कौडविक मूलशब्दस्य पदमस्ति. कौडविकः कुडवपरिमित व्रीहवापयोग्यक्षेत्रम्. अकारान्तत्रिशलिङ्गेषु भवितुमर्हति. प्रास्तिक मूलशब्दस्य पदमस्ति. प्रास्तिकः एतदपि एक मेजर्मेण्ट् अस्ति. प्रस्त इत्युक्ते 768 ग्राम्स्. करी कुडव इत्युक्ते 192 ग्राम्स्. पुनरेकवारम् द्विपूर्वं शम्बाकृतमपीहान् द्रोणाढकादिवापादौ द्रौणिकाढकिकादयः. द्विगुणाकृते तु तत्सर्वं द्विपूर्वं शम्बाकृतमपीहान् द्रोणाढकादिवापादो द्रौणिकाढकिकादयः. खारीवापस्तु खारीक उत्तमर्नादयस्त्रिषो उन्नपुंसकयोर्वप्रहान् केदारः क्षेत्रमस्यतो. कारीपरिमितव्रीहवापयोग्यक्षेत्रं वयं दृष्टवन्तः. कारी इत्युक्ते 608 ग्राम्स्. इदानीं मुद्रणदोषमस्ति. न 196 किलो 608 ग्राम्स्. एतत् बृहत् कृष्णक्षेत्रम् अस्ति. अकारान्त पुल्लिङ्ग वप्र मूलशब्दस्य पदमस्ति. वप्रः अकारान्त पुल्लिङ्ग केदार मूलशब्दस्य पदमस्ति. केदारः
अकारान्त नपुंसकलिङ्ग क्षेत्रमूलशब्दस्य पदमस्ति क्षेत्रम्. पदानि सर्वे सर्वाणि पर्यायपदानि एव. अर्थः क्षेत्रम्, क्षेत्रम् इत्युक्ते यदि वप्रः इत्युक्ते दुर्गनगरे परिकाय उद्धृत मृत्तिका मृत्तिकाः उपबद्धे यत् परि प्राकारो निवेशयते तत् वक्रः इति शब्दकल्पद्रुमस्य व्याख्यानम् अस्ति. आङ्ग्लभाषां वदामि चेत् रेम्पार्ट्, अर्थ्वर्क्, मौण्ट्, हिलक्, मड् वाल्, अर्थ् और् बेङ्क्, रेस्ड् एस् अ वाल् और् बट्रस् और् एस् एस् द फौण्डेशन् आफ् अ बिल्डिङ्ग्. केदारः इत्युक्ते के जले दार आदरो यस्य केदारः. यद्वा केन जलेन ध्रियते आद्रियते इति केदारः इत्युक्ते फील्ड् अण्डर् वाटर्. यदि कृष्टिक्षेत्रं जलमाध्यमेन अस्ति तद् केदारः वक्तुं शक्यते. उत्तमर्नादयस्त्रिषु उन्नपुंसकयोरवप्रहान् केदारः क्षेत्रमस्यतु. खारी वापस्तु खारीक उत्तमर्नादयस्त्रिषु उन्नपुंसकयोरवप्रहान् केदारः क्षेत्रमस्यतु. कैदारकं स्यात् कैदार्यं क्षेत्रं कैदारिकं गणे लोष्टानिलेष्टवः पुंसि कोटिशो लोष्टभेदनः. परन्तु नपुंसकलिङ्ग कैदार्य मूलशब्दस्य पदमस्ति कैदार्यं. परन्तु नपुंसकलिङ्ग क्षैत्रमूलशब्दस्य पदमस्ति क्षैत्रम्. अकारान्त नपुंसकलिङ्ग कैदारिकमूलशब्दस्य पदमस्ति कैदारिकम्. अर्थः एतानि पदानि सर्वे पर्यायपदानि एव. क्षेत्रगणम् इत्युक्ते बहूनि कैदाराणि सन्ति चेत् कैदारकम् इति वयं वदामः. कैदारकम् इत्युक्ते केदाराणां समूहः. अग्रे गच्छामः. अकारान्त पुल्लिङ्गं वा नपुंसकलिङ्गं वा लोष्टमूलशब्दस्य पदमस्ति लोष्टम्. उकारान्त पुल्लिङ्ग लोष्टु मूलशब्दस्य पदमस्ति लेष्टु मूलशब्दस्य पदमस्ति लेष्टुः. लेष्टुः एवं लोष्टं पदौ पर्यायपदौ एव. मृत्कण्ठः इत्युक्ते मृत्तिका कण्ठं. मृत्तिका इत्युक्ते मडन् मड् वेसल्. वयं सर्वे जानीमः आर्यशतकमध्ये एकः प्रसिद्धः श्लोकः अस्ति. शिवशिव पश्यन्ति शमं श्रीकामाक्षिकटाक्षिताः पुरुषाः द्विगुणं भवनं मित्रं मित्रं लोष्टं च युवतिबिम्बोष्टं. लोष्टं युवतिबिम्बोष्टम् एतौ पदौ पर्याय एव इति शिवशिव पश्यन्ति पुरुषाः दृश्यते. अकारान्त पुल्लिङ्ग
कोटिश मूलशब्दस्य पदमस्ति कोटिशः अकारान्तपुल्लिङ्ग लोष्टभेदन मूलशब्दस्य पदमस्ति लोष्टभेदनः एतौ पदौ पर्यायपदौ एव द्वयोः पदद्वयोः लोष्टभेदनकाष्ठम् इत्युक्ते कोटिशः इत्युक्ते यदि कोट्या अग्रेण शयति नाशयति चूर्णाकरोति इत्यर्थः कोटिशः लोष्टभङ्गसाधन मुद्गरः मुद्गरः इत्युक्ते वयं सर्वे जानीमः हेमर् यदि वयं लोष्ट मड् भङ्गं साधनं भङ्गसाधनम् अस्ति किल तत् चित्रं वयं द्रष्टुं शक्नुमः पुनरेकवारं शृणुमः कैदारकं स्यात् कैदार्यं क्षेत्रं कैदारिकं गणे लोष्टानिलेष्टः पुंसि कोटिशो लोष्टभेदनः कैदारकं स्यात् कैदार्यं क्षेत्रं कैदारिकं गणे राजनं तोदनं तोत्रं खनिस्त्रमवदारणे दात्रं रवित्रमाबन्धः योत्रं योक्त्रमथो बलम् प्रवाचन मूल नपुंसकलिङ्गमूलशब्दस्य पदमस्ति प्राजनम् अकारान्त नपुंसकलिङ्गतोदनमूलशब्दस्य पदमस्ति तोदनम् एतौ पदौ पर्यायपदानि एव इदानीं पश्यामः प्राजनम् इत्युक्ते वृषभ वृषभादि प्रेरणदण्डः बुल्विप् आङ्ग्लभाषां वदामि चेत् अकारान्त नपुंसकलिङ्ग तोत्र मूलशब्दस्य पदमस्ति तोत्रम् अकारान्त नपुंसकलिङ्ग खनित्र मूलशब्दस्य पदमस्ति खनित्रम् खनित्रम् इत्युक्ते स्पेट् वयं सर्वे जानीमः दात्रम् इत्युक्ते तृणच्छेदन आयुधम् तृणम् इत्युक्ते ग्रासम् इति वयं सर्वे दृष्टवन्तः तृणच्छेद आयुधम् इत्युक्ते दात्रं सिकल् आङ्ग्लभाषां वदामि चेत् अकारान्तपुल्लिङ्ग आबन्धमूलशब्दस्य पदमस्ति आबन्धः एवम् अकारान्तनपुंसकलिङ्ग योत्रमूलशब्दस्य पदमस्ति योत्रम् आबन्धः एवं योत्रम् इत्युक्ते योक् आङ्ग्लभाषां योक् इति प्रायः मूलशब्दः अस्ति योत्रम् इति अहं मन्ये फलम् अकारान्त नपुंसकलिङ्गफलमूलशब्दस्य पदमस्ति फलम् फलम् इत्युक्ते लाङ्ग्लस्य लाङ्ग्लमित्युक्ते प्लौ लाङ्ग्लस्यादस्थलोः काष्ठम् लोहकाष्ठम् इत्युक्ते फलम् इत्युक्ते the plowshare
what is used to plow. Langlam ityukte halam. Iti vayam agre pashyam. Prajanam todanam totram khanitram avadarane jatram ravitramabandhaha yotram yoktramatho balam. Prajanam todanam totram khanitram avadarane jatram ravitramabandhaha yotram yoktramatho balam. Nirisham kutakam phalaha kushako langalam phalam godaranam kathirotha shamya Vinisham evam kutakam alaha krishikaha etani padani sarve padani pariyaya padani eva artha asti langlasya dastaloha kashtam इति वयं सर्वे दृष्टवन्तः. अग्रे गच्छामः. हलं लाङ्ग्लं लाङ्गलं हलं गोदारणं एवं सीरः एतानि पदानि सर्वे पर्यायपदानि एव. इत्युक्ते हलं हलम् इत्युक्ते क्लौ वयं सर्वे जानीमः. बलरामः अस्ति हल हलायुधपाणि. युगस्य कीलकः इत्युक्ते शम्या इत्युक्ते युगस्य कीलकः अकारान्त पुल्लिङ्गशब्द मूलशब्दः युगकीलक मूलशब्दस्य पदमस्ति युगकीलकः इत्युक्ते योक् योक्पिन् यदि वृषभद्वयोः स्तः चेत् तत् बन्धनं कृत्वा कृषिकं करोमि. गोदारणं कतीरोथ शम्या स्त्रीयुगकीलकः निरीशं कुटकं फालः कृषको लाङ्गुगलं फलम् गोदारणं कतीरोथ शम्या स्त्रीयुगकीलकः. पूर्व नाम अस्ति क्षीरध्वज. ईशालाङ्गलदण्ड स्यात् सीतालाङ्गलपद्धतिः पुंसि मेभिः खले दारु न्यस्तं यत् पशुबन्धने. नमस्कारं तु स्त्रीलिङ्गमूल ईशामूलशब्दस्य पदमस्ति ईशा. अकारान्त पुल्लिङ्ग लाङ्गलदण्ड मूलशब्दस्य पदमस्ति लाङ्गलदण्डम् अर्थः पर्याय एव. हलयुगयो हलयुगयोर्मध्ये काष्ठम् इत्युक्ते हलयोर्मध्ये यद् काष्ठमस्ति तत् ईशा एवं लाङ्गलदण्डः. आकारान्त स्त्रीलिङ्ग सीतामूलशब्दस्य पदमस्ति सीता. ईकारान्त स्त्रीलिङ्ग इकारान्त स्त्रीलिङ्ग लाङ्ग्ल पद्धति मूलशब्दस्य पदमस्ति लाङ्ग्लपद्धतिः. लाङ्ग्ल लाङ्ग्लकृतरेखा लाङ्ग्लकृतरेखा इत्युक्ते रेखा इति वयं जानीमः. लाङ्ग्लकृतरेखा इत्युक्ते सीता इति वयं दृष्टवन्तः.
ikaranta pulinga medhi mula shabdesya padamasti medhi ukaranta napumsakalinga kaledaru mula shabdesya padamasti kaledaru ityukte pashu bandana stambaha yadi vayam threshing kurmaha chet पशुबंधः स्तंभम् अस्ति मध्ये तद् मेदिः इति वक्तुं शक्नुमः ईशालाङ्गलदण्डस्यात् सीतालाङ्गलपद्धतिः पुंसि मेभिः खलेदारो न्यस्तं यत् पशुबन्धने ईशालाङ्गलदण्डस्यात् ओम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति शांति शांति